सोम प्रजावत्सोऽभिसो अहम् दुष्टमहं दुरुषः यास्ते सोम प्राणागस्ताञ्जुहोमि त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् ब्रह्महत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रान्तिं पुनन्ति। ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अद्यानो देव सवितः प्रजावत्साभिः सौभगम् परा दुष्स्वप्नियगुंसुव विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्महासुव मधुवाता ऋतायते मधुक्षरन्ति सिन्धवः मानवीर्नसमोषधीः मधुनक्तमुदोषसि मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुं अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। यदिमं त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् भ्रूणहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति। ॐ ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मा देवानां पदवीः कवीनामृषर्विप्राणां मणिजो मृगाणां श्येनो गृध्राणाविस्वधिर्वनानागुं सोमः पवित्रमत्येतिरे भन्ने हंसश्रुतिषद्वसुरन्तरिक्षसद्धोता वेदिषदतिथिर्दुरोणसद् वृषद्वरसदृतसद्यो वसदब्जा भोजा ऋतजा अद्रिजा ऋतं बृहत् ऋचेत्वा समित्स्रवन्ति सवितोलहीनाः अन्तर्घृता मनसा पूयमानाः घृतस्य धारा चाकशीनी हिरण्ययो वेतसो मध्य आसाम् तस्मिन् सुपर्णो मधुकृत्कुलाये भजन्नास्ते मधुदेवताभ्यः तस्याशते हरयः सप्ततीरे स्वधान् दुहाना अमृतस्य धारा यदिदं त्रिसुपर्णमयाचितं ब्राह्मणाय दद्यात् वीरहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति। ॐ।